लघुकथाः एतावता अनूदिताः इति चिन्तयामि। यदा तावत् अनुवादे किञ्चिदिव अनुभवः प्राप्तः, ततः परम् अनुवादस्य थियरी यत् भवति, अनुवादस्य तत्त्वं, तद्विषये अपि किञ्चित् अध्ययनं करणीयमिति मनसि विचारः आगतः। तावता वस्तुतः अस्माकं भारतदेशे अपि ट्रान्स्लेशन् स्टडीस् इति विषये केषुचन विश्वविद्यालयेषु अध्यापनादिकम् अध्ययनम् च आरब्धमासीत्। तद्विषये किञ्चिदिव इतस्ततः अवलोकनं कृतम्, किन्तु अनुवादविषये कुत्रचित् एतावता मया एवं यथा इदानीं क्रियमाणमस्ति तद्रूपेण भाषणं वा बोधनं वा उद्बोधनं वा न कृतमस्ति। अतः अयम् अनुभवः इदं प्राथम्येन प्राप्तः। अहम् एकं प्रेजेंटेशन् रूपेण प्रदर्शयामि, तत्रैव ममापि सौकर्यं भवति, श्रोतॄणामपि तथा स्यात् इति विचिन्त्य। अनुवादः इत्युक्ते विषयः कः भवति इति चेत्, एकस्यां भाषायां किञ्चित् लिखितमस्ति, वाक्यं वा वाक्यसमूहः वा, वाक्यसमूहः इति पदेन किमुच्यते इत्युक्ते अस्माकं संस्कृतभाषायां यद् वाक्यशास्त्रमस्ति, सामान्येन वाक्यशास्त्रम् इति पदेन मीमांसाशास्त्रम् उच्यते, किन्तु केवलं वाक्यशास्त्रम् इति मीमांसा इति वयं न वदामः। वाक्यशास्त्रम् इत्यस्य वाक्यस्य अर्थनिर्णायकं शास्त्रम् इति सम्प्रति मया उच्यमान संदर्भे गृह्यताम्। वाक्यस्य निर्णयाय यानि शास्त्राणि प्रवृत्तानि, तेषु शास्त्रेषु महावाक्यमिति एका धारणा वर्तते। महावाक्यम् इत्युक्ते सामान्येन वयं किं वदामः इत्युक्ते व्हाट इज अ सेंटेंस, वाक्यम् इत्युक्ते किम्। इदानीम् अत्यन्तं सरलतया वक्तव्यं चेत् यत् अस्माकं सर्वेषां बोधगोचरं भवति, आङ्ग्लभाषायां वा अन्य भारतीयभाषायां वा फुल स्टॉप इति, अथवा भारतीयभाषायां फुल स्टॉप न भवति, दण्डचिह्नं भवति। कानिचन पदानि, तेषां पदानाम् अन्ते एकं दण्डचिह्नम् अस्ति अथवा एकं फुल स्टॉप चिह्नम् अस्ति, तथा उच्यते तदेकं वाक्यम्। इतोपि किञ्चित् परिशील्य वक्तव्यं चेत्, यत्र कानिचन पदानि परस्परम् अर्थदृष्ट्या संदृब्धानि सन्ति, संपृक्तानि सन्ति, तदेकं वाक्यम्। यथा अहम् अनुवादं करोमि इत्युच्यते, अत्र अहम् अनुवादं करोमि इति पदत्रयमस्ति। एतेषु पदेषु अर्थदृष्ट्या परस्परं सम्पर्कः वर्तते। एकं क्रियापदमस्ति, तस्य कर्तृपदमस्ति, तस्य कर्मपदमस्ति, सम्पूर्णं मिलित्वा एकम् अर्थं द्योतयति, तद् वाक्यम् इति वयं स्वीकुर्मः। इदानीं महावाक्यम् इत्युक्ते किम् इति चेत्, तत्र वाक्यानां समूहः भवति, किन्तु तैः वाक्यसमूहैः अपि यथा पदानि परस्पर संदृब्धानि परस्पर संपृक्तानि भवन्ति अर्थदृष्ट्या, एवञ्च पदानि मिलित्वा एकमर्थं
बोधयन्ति, तद्वत् यदि वाक्यानि परस्परं संदृग्धानि भवन्ति अर्थदृष्ट्या, पुनश्च तैः वाक्यैः मिलितैः कश्चिदेकः अर्थः बोध्यते, उपस्थाप्यते, तदा तद् महावाक्यम् इति वदन्ति। अतः किमर्थम् एतावत् महावाक्यपर्यन्तम् आगतम् इत्युक्ते, यदा एकस्यां भाषायां प्रयुक्तस्य एकस्य वाक्यस्य वा वाक्यसमूहस्य इत्युक्ते महावाक्यस्य अर्थम् अनपहाय अपरिवर्त्य भाषान्तरेण कथनं क्रियते, सा प्रक्रिया अनुवादः इति उच्यते। अर्थस्य त्यागः न स्यात्, अर्थस्य अन्यथाकरणं न स्यात्। अहम् अनुवादं करोमि इत्यस्य अहं करोमि इति I do इति मया आङ्ग्लभाषायाम् अनुवादः कृतश्चेत् अत्र अर्थस्य त्यागः अस्ति। अनुवाद इति यः शब्दः अथवा अनुवाद इति यत् पदं, तस्य अनुवादः, अनुवादपदस्य अनुवादः आङ्ग्लवाक्ये न जातः। अहं करोमि, I do इति जातम्। So this is not translation. Idam translation ayam anuvadah iti vaktum न शक्यते। अर्थस्य परित्यागः न स्यात्, एवमेव अर्थस्य परिवर्तनमपि न स्यात्। इदानीम् अहम् अनुवादं करोमि इत्युक्ते वस्तुतः कश्चित् किं करोति, एकं पत्रं दृष्ट्वा अपरस्मिन् पत्रे भाषान्तरेण लिखति, तद्दृष्ट्वा I write अथवा I am writing इति लिख्यते चेत् तत्र अर्थस्य परिवर्तनं जातम्। अहम् अनुवादं करोमि इत्यस्य आङ्ग्लभाषायाम् अनुवादकरणकाले I am writing इति उच्यते चेत् अर्थस्य परिवर्तनं जातम्। That is not also a translation. तत्र उदाहरणार्थं वयं पश्यामः, सत्यमेव जयते, ट्रूथ अलोन ट्रायम्फ्स इति प्रख्याताः अनुवादाः। विद्ययामृतमश्नुते, वन अटेन्स इम्मोर्टलिटी थ्रू नॉलेज, धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः, मामका पांडवाश्चैव किमकुर्वत संजय। ओ संजय, what did my sons and others and Pandu's sons and others actually do when, eager for battle, they assembled on the sacred field of the Kurukshetra, field of the Kurus. एते अनुवादाः साक्षादेव प्रख्यातेभ्यः प्रख्यातानाम् अनुवादकानाम् अनुवादेभ्यः स्वीकृताः अनुवादाः। इमे अनुवादाः मया न कृताः, आदर्शत्वेन प्राप्ताः, स्थापिताः। अत्र वयं पश्यामश्चेत् सत्यमेव जयति इति संस्कृतभाषायां रचितं वाक्यं, तस्य आङ्ग्लभाषायाम् अनुवादः ट्रूथ अलोन ट्रायम्फ्स इति अस्ति। अत्र किं जातं, सत्यमेव जयते इत्यत्र पदत्रयमस्ति, ट्रूथ अलोन ट्रायम्फ्स इत्यत्रापि पदत्रयमस्ति, विद्यया अमृतम् अश्नुते पदत्रयमस्ति। किन्तु यदा आङ्ग्लभाषायाम् अनुवादं कुर्मः तदा तु पदानां संख्या वर्धिता। धर्मक्षेत्रे कुरुक्षेत्रे इत्यत्रापि फील्ड ऑफ द कुरुस् इति वस्तुतः साक्षात् मूले नास्ति, तद् योजितम् अर्थस्य स्पष्टीकरणाय। एवं रूपेण अनुवादस्य विविधता भवति। अतएव एकः एव विषयः बहुभिः अनुवादः क्रियते चेदपि पुनः नूतनतया अनुवादस्य नाम स्थानमस्ति, प्रसङ्गः वर्तते, कर्तुं शक्यते। यतः एकस्य अनुवादः अपरस्य अनुवादात् केनचित् रूपेण भिद्यते। इदानीं पश्यामश्चेत् विद्यया अमृतम् अश्नुते इत्यत्र विद्यया, विद्या इति नॉलेज,
अमृतम इमोर्टलिटी अश्नुते अटैनिंग इति तर्हि वन थ्रू इति पदद्वयं किमर्थं योजितम् इत्युक्ते अन्यथा अर्थस्य स्पष्टता न भवति। अपि च विद्यया इति यत् तृतीयान्तं पदमस्ति तृतीयान्त पदं नाम विद्या इति शब्देन सह विभक्ति योजनेन कश्चित् अर्थः अस्माभिः उच्यते। आंग्ल भाषायां विभक्तेः स्थानं गृह्णाति प्रिपोजिशन अथवा पोस्टपोजिशन तादृशम्। अत्र थ्रू इति प्रिपोजिशन यदि वयं त्यजामः तर्हि अर्थः एव न भवति वस्तुतः। अतः कुत्रचित् एतादृश पदानां योजनम् आवश्यकमस्ति। आवश्यकमस्ति इत्युक्ते करणीयमेव अस्ति अकॉर्डिंग टू द ग्रामर ऑफ द टार्गेट लैंग्वेज। टार्गेट लैंग्वेज इत्युक्ते किम् इत्युक्ते इदानीं वयं भवन्तः पश्यन्तु अत्र वामतः यदस्ति तत् सोर्स लैंग्वेज भवति, दक्षिणतः यदस्ति तत् टार्गेट लैंग्वेज भवति। नाम सत्यमेव जयते इति संस्कृतं तत् सोर्स अस्ति, ट्रूथ अलोन ट्रायम्फ्स इति एतद् यदस्ति तत् टार्गेट अस्ति। अनुवादे सर्वदा एवं सोर्स लैंग्वेज टार्गेट लैंग्वेज भवति। टार्गेट लैंग्वेज मध्ये कदाचित् किं भवति यादृशी संरचना सेंटेंस कंस्ट्रक्शन एंड ग्रामर सोर्स लैंग्वेज मध्ये अनुवाद्य भाषायां वर्तते। सा एव संरचना अनूदित भाषायां न स्यात्। तदा तावत् एतादृश पोस्टपोजिशन्स प्रीपोजिशन्स एतादृशानाम् अन्यविध चिह्नानां प्रयोगः करणीयः भवति। अनुवादस्य परिसरः कुत्र? अद्य तु मया केवलं सामान्येन भूमिकारूपः एव विषयः उपस्थाप्यते, बहु गंभीरं न गच्छामः इत्येव अद्य चिन्तितमस्ति मया। अतः बहुविधाः प्रश्नाः भवेयुः। तेषां प्रश्नानां कदाचित् अग्रे समाधानं वयं चिन्तयामः। साहित्यानुवादः कस्याश्चन साहित्यकृतेः भाषान्तरेण अनुवादः। उदाहरणार्थम् अभिज्ञानशाकुन्तलस्य अनुवादः कृतः। टेक्निकल लिटरेचर इति वदन्ति, तांत्रिक वाङ्मयः। तांत्रिक तन्त्रशब्देन केवलं पूजा संबद्धं यत् तन्त्रम् आगमशास्त्रम् अस्ति तन्न, एनी काइंड ऑफ तांत्रिक टेक्निकल लिटरेचर यथा अर्थशास्त्रः, आयुर्वेद ग्रन्थानां, रसशास्त्रीय ग्रन्थानां एतादृशाः ये ग्रन्थाः सन्ति तेषाम् अनुवादः। साहित्यानुवादापेक्षया एते अनुवादाः भिद्यन्ते। कारणम् इदानीम् अर्थशास्त्रानुवादकाले केचन तादृशाः शब्दाः भवेयुः येषां डोमेन स्पेसिफिक मीनिंग अस्ति। डोमेन स्पेसिफिक मीनिंग इत्युक्ते वयम् उदाहरणार्थं पश्यामः। इदानीं कश्चन व्याकरणं पठति, तस्य कृते यदि वयं वदामः वृद्धिः इति, तस्य यादृशः बोधः भवति। नाम व्याकरण अध्ययन संदर्भे वृद्धि शब्दस्य अथवा गुण शब्दस्य यः अर्थः बुध्यते सः अर्थः व्याकरणातिरिक्त प्रयोगस्थले न भवति। व्याकरणे तावत् वृद्धिः नाम आ ए ओ आ ऐ औ एते त्रयः वर्णाः। अन्यत्र वृद्धिः इत्युक्ते टू ग्रो, तस्य एधनं पोषणम् इत्यर्थः भवति। गुणः इति शब्दः अस्ति। इदानीं यदि व्याकरणाध्ययन संदर्भे गुणः इति वदामः तर्हि अ ए ओ इति त्रयाणां वर्णानां बोधः भवति।
यदि सांख्य दर्शनम अथवा योग दर्शनम तस्य अध्ययन संदर्भे गुणः इति वदामः तदा सत्वं रजः तमः इति त्रितयस्य बोधः भवति। यदि न्याय ग्रंथस्य अध्ययन संदर्भे वदामः तदा चतुर्विंशति रूप रसादयः 24 गुणाः। यदि साहित्य शास्त्रस्य अध्ययन संदर्भे वदामः तदा प्रसादः माधुर्यम् ओजः एतादृशानां बोधः भवति। एवञ्च एकस्य एव शब्दस्य शास्त्रान्तरेषु भिन्न भिन्नाः अर्थाः भवन्ति। So these are domain specific meanings. अतः तांत्रिक टेक्निकल लिटरेचर यदा अनूद्यते तदा इदं डोमेन स्पेसिफिक मीनिंग यदस्ति तस्य अत्यन्तं सावधानतया अनुवादः करणीयः भवति। दार्शनिकानुवादः दर्शनशास्त्रीय ग्रन्थानाम् अनुवादः तत्र तस्य भाषा तस्य धरणं प्रकारः सर्वं भिद्यते। लीगल टेक्स्ट्स् इति धर्मशास्त्रीय ग्रन्थाः तेषामपि अनुवादकाले किञ्चित् अन्यादृशं भवति। अनन्तरं अम्यूज़मेंट ट्रांसलेशन फॉर द पर्पस ऑफ अम्यूज़मेंट एंटरटेनमेंट यथा वयं पश्यामः विविध चलचित्रेषु सबटाइटल्स भवन्ति। एकस्यां भाषायां निर्मितं चित्रं तस्य डबिंग भवति अन्य भाषायां। Those are all translations and these translations also need some special experience. तत् कथमिति चेत् इदानीं सबटाइटल्स् इति चिन्तयन्तु। एकं चित्रं प्रचलति इति चिन्तयन्तु। तस्मिन् चित्रे एकः जनः अत्यन्तं वेगेन भाषते। इदानीं तस्य एकं 2 सेकंड क्लिप अस्ति। तत् 2 सेकंड क्लिप मध्ये तेन चिन्तयन्तु 25 पदानि तेन उच्चारितानि। इदानीं यदा भाषान्तरेण तस्य डबिंग क्रियते तदा मूल भाषातः अनुवाद भाषा स्थापन काले तावन्ति पदानि तावता एव समयेन वक्तव्यानि अर्थः समानः स्यात् तावदेव न शब्दाः तथा चेतव्याः भवन्ति येन तस्य लिप् अपि सम्यक् मैच भवेत्। इदानीम् एषः प इति वदति मूले अत्र तु उच्चारणकाले स इति अस्ति चेत् तद् लिप् अपि मैच न भवति। सो तत्र किञ्चित् वैरस्यमपि कदाचित् जायते। अतः यावच्छक्यं तत्र सामीप्यम् अपेक्षितमस्ति ध्वनिदृष्ट्या। अतः तत्रापि किञ्चन विशिष्टमेव कौशलम् अपेक्षितं भवति। सबटाइटल्स विषयेपि एवमेव। इदानीम् अनुवादः द्विविधः भवति। एकमस्ति यत् दीर्घकालस्थायी भवति, अपरमस्ति यत् तात्कालिकं भवति। इंटरप्रिटेशन एंड ट्रांसलेशन। इंटरप्रिटेशन कुत्र भवति? यत्र एकः जनः वदन्, यथा इदानीम् अहं वदन् अस्मि। इदानीं ये मम श्रोतारः सन्ति ते कदाचित् संस्कृतभाषाम् अवगन्तुम् अक्षमाः भवन्ति चेत् मया सह अपरः कश्चन जनः भवति। सः जनः मदुक्तं श्रोतृभिः बोद्धव्यायां भाषायाम् अनूद्य कथयति। So that is instant translation, but not written.
वाक्यस्य, सो दट इज कॉल्ड इंटरप्रिटेशन। एतत्तु बहुत्र दृश्यते इदानीं, विशेषतः डिप्लोमेटिक यदा मीटिंग्स भवन्ति, राष्ट्रनायकानां परस्परं मीटिंग भवति, तत्र सर्वत्रापि प्रत्येकं राष्ट्रनायकेन सह कश्चन इंटरप्रेटर अवश्यं भवति। पुनश्च विरचितस्य ग्रन्थस्य भाषान्तरेण लेखनं, दट इज ट्रांसलेशन। देयर इज अनदर अपरा कश्चन विषयः भवति ट्रांसलिटरेशन, लिप्यन्तरीकरणं। लिप्यन्तरेण कथनम्, इदं यथा अत्र प्रथमं तावत् देवनागर अक्षरेण वर्तते, ततः परं रोमन् डायाक्रिटिक् इति वदन्ति, IAST तद्रूपेण वर्तते, ततः परं मलयाळ लिप्या वर्तते, ततः परं तेलुगु लिप्या वर्तते, ततः परं कन्नड लिप्या वर्तते। एक एव शब्दः, वाक्यमपि तथावत् रामः वनं गच्छति इति लिखामः, भिन्न भिन्न लिपिषु लिखामश्चेदपि भाषायां परिवर्तनं नास्ति, केवलं लिप्यन्तरीकरणम् अस्ति। अयम् एकः विषयः, अत्र बहु विस्तरं न कुर्मः। इदानीम् अस्ति अत्यन्तं महत्वपूर्णः विषयः भवति अनुवादस्य विश्वसनीयता पुनश्च सुखपाठ्यता, द फेथफुलनेस वर्सेस रीडेबिलिटी। विश्वसनीयता नाम यथा शब्दं यथा भावम् अनुवादः, वर्ड्स टोन सर्वं यथा मूले अस्ति तथा तस्य अनुवादः क्रियते, तर्हि अनुवादः विश्वसनीयः भवति। किन्तु अनुवादस्य विश्वसनीयतायां सत्यां कदाचित् अनुवादः सुखपाठ्यः न भवति। अतः सुखपाठ्यता अपि भवेत्, विश्वसनीयता अपि स्यात्। तत्रैव अनुवादकस्य सर्वापेक्षया अधिक समस्या अनुवादकेन अनुभोक्तव्या भवति। वयम् अग्रिमदिनेषु अस्मिन् विषये इतोपि विस्तरेण चर्चां करिष्यामः। अत्र एकम् उदाहरणम् उपस्थाप्यते, कश्चन अत्यन्तं प्रसिद्धः श्लोकः, काककृष्ण पिककृष्ण को भेदः पिककाकयोः वसन्तकाले सम्प्राप्ते काकः काकः पिकः पिकः। वर्ड टू वर्ड अनुवादः क्रियते, शब्दशः अनुवादः क्रियते चेत् काकः कृष्णः, द क्रो इज ब्लैक, पिकः कृष्णः, द कक्कू इज ब्लैक, को भेदः पिककाकयोः, व्हाट इज द डिफरेंस बिटवीन ए क्रो एंड ए कक्कू, वसन्तकाले सम्प्राप्ते व्हेन स्प्रिंग अराइव्स, काकः काकः, द क्रो इज ए क्रो, पिकः पिकः, द कक्कू इज ए कक्कू। साक्षात् अनुवादः वर्तते, विश्वसनीयः अनुवादः वर्तते, कुत्रापि सन्देहः नास्ति। किन्तु इदानीं कश्चित् नाम इदानीम् अहं संस्कृत सुभाषितानि पठितुम् इच्छामि इति कृत्वा सः संस्कृतं बहु सम्यक् न जानाति, अनुवादसहितं ग्रन्थं स्वीकरोति। एतादृशः एकः अनुवादः अस्ति। अपरः ग्रन्थः अस्ति, तत्र किमस्ति, द्वितीयः अनुवादः वर्तते, दो बोथ द crow and the cuckoo are black, spring reveals their difference, only the cuckoo sings sweetly। अत्र साक्षात् शब्दशः अनुवादः नास्ति, किन्तु यः भावः मूललेखकस्य वक्तव्यः अस्ति, यः यं भावं मूललेखकः वक्तुम् इच्छति, सः भावः अत्र अस्ति। इदानीं किं ग्रहणीयम्, उभयत्रापि समस्या वर्तते। यदि द्वितीयम् अनुवादं स्वीकुर्मः तस्य तु सुखपाठ्यता वर्तते, मनोरञ्जकता वर्तते, भावमपि सम्यक् एव प्रकटयति, किन्तु केचन शब्दाः परित्यक्ताः इव दृश्यन्ते। किन्तु पूर्वतनः यः अनुवादः अस्ति तत्र साक्षात् शब्दशः अनुवादः वर्तते, किन्तु किं तेन शब्दशः अनुवादः कृतश्चेदपि अयम् अनुवादः सर्वेषां
मनोरञ्जकः भवति, बोधकारकः भवति वा न वा इति प्रश्नः अस्ति। इदानीं यः अनुवादकः भवति तस्य सः तस्य पुरतः एषा समस्या भवति, मया कीदृशः अनुवादः कर्तव्यः। प्रथमः यः अनुवादः अस्ति स एव नाम तादृशः अनुवादः कर्तव्यो वा, द्वितीयः यः अनुवादः अस्ति तादृशः अनुवादः कर्तव्यो वा। अनुवादं किमर्थं कुर्मः, अनुवादस्य प्रयोजनं किं, समस्यायाः विषयः यदा आगतः तदा प्रथमः प्रश्नः अयं भवति, यत्र समस्या अस्ति तत्र किमर्थं गन्तव्यम् इति। इदानीम् अनुवादकरणकाले एतादृश्यः समस्याः सन्ति इति उच्यते, किमर्थं भोः अनुवादः करणीयः इत्येव प्रथमप्रश्नः। अनुवादेन ज्ञानस्य प्रसारः भवति। वयं दृष्टवन्तः अत्यन्तं प्राचीनकाले सुश्रुतसंहिता आरव्यभाषया अनुवादः कृतः आसीत्, अनूदिता आसीत्। अतः देशात् देशान्तरं प्रति ज्ञानं प्रसरति। एवमेव कालात् कालान्तरे ज्ञानं प्रसरितं भवति। प्लेटो, अरिस्टोटल इत्यादीनां लेखाः अरबीयभाषया अनूदिताः, ततः परं ततः पुनः तेषां पाश्चात्य आंग्लादि भाषासु अनुवादः जातः। That made the entire base of Western philosophical thoughts. अतः देशात् देशान्तरं कालात् कालान्तरं प्रति ज्ञानस्य प्रसारे अनुवादस्य महती भूमिका वर्तते। यदि अनुवादः न जातः स्यात् तर्हि समग्र प्रपञ्चे याः सभ्यताः संस्कृतयः विकसिताः तेषु परस्परं भावविनिमयः न स्यात्। 8th century AD क्रिस्तोत्तर 8म शताब्द्यां बाग्दाद नगर्यां कश्चित् खलीफा आसीत्, अब्बासीद् इति। सः एकं ग्रन्थालयम् अथवा एकां संस्थां निर्मितवान्। That is known as the house of knowledge इति वदन्ति। तत् अरबीय भाषायां किमपि स्यात्, the house of knowledge। तत्र किम् आसीत्, तत्र अनुवादकानां परिपोषणं भवति स्म। ते अनुवादकाः ग्रीक, लातिन, संस्कृतादि भाषासु लिखितानां ग्रन्थानां अरबीय भाषया अनुवादं करोति स्म, कुर्वन्ति स्म। बहवः तादृशाः अनुवादकाः तेन तत्र नियोजिताः आसन्। That became a great repository of knowledge. भारतवर्षे मुघल शाहजहान् इति कश्चित् राजा आसीत्। तस्य पुत्रः आसीत् औरङ्गजेब। औरङ्गजेबस्य ज्येष्ठः भ्राता आसीत् दाराशिको। दाराशिको उपनिषदां अरबीय भाषायाम् अनुवादं स्वयं कृतवान्। किन्तु सः अनन्तरकाले औरङ्गजेबेन मारितः। रवीन्द्रनाथ ठाकुर महोदयः गीताञ्जलि काव्यग्रन्थस्य प्रथमं तावत् वङ्गभाषायां स्वयं लिखितवान्, स्वयमेव तस्य अनुवादं कृतवान्। तेन सः नोबेल् पुरस्कारं प्राप्तवान्। तस्य नोबेल् पुरस्कारप्राप्तिः तावत् तस्य चिन्ता नास्ति, तत् तेन प्राप्तम् इति अस्माकं गौरवमेव। किन्तु नोबेल् पुरस्कारं विना अन्यत् तस्य महत् प्रयोजनं नाम भारतीयं यत् चिन्तनमस्ति, औपनिषदं चिन्तनमस्ति, तत् औपनिषदं चिन्तनं तावत्पर्यन्तं ये तावद् उपनिषदादिकं पठन्ति स्म तेषां पुरतः आसीत्। एतेन
ये सामान्य पाठकाः काव्यादिकं पठन्ति तेषां पुरस्तादपि एतादृशं चिन्तनम् उपस्थापितम्। तत् एकः गीताञ्जलि इति यः ग्रन्थः रवीन्द्रनाथठाकुरेण आङ्ग्लभाषया रचितः, अस्य ग्रन्थस्य भूमिकां लिखितवान् अपरः कश्चन अत्यन्तं प्रसिद्धः महाकविः डब्ल्यू बी यट्स्। सः भूमिकाभागः अस्माभिः पठ्यते चेत् बहुविधं नवीनं चिन्तनम् उपस्थापितं भवति। समयः स्वल्पः अस्ति, अहं शीघ्रं शीघ्रं गच्छामि। ज्ञानस्य विश्वजनीनता अनुवादं विना न सम्भवति। वेदः अस्ति, सर्वविध ज्ञानस्य आकरः इति वयं वदामः, किन्तु यदि तस्य अनुवादः न स्यात्, विश्वजनीनता इत्युक्ते प्रापञ्चिकजनानां पुरतः भारतात् बहिः ये तिष्ठन्ति तान् त्यजामश्चेदपि अस्मादृशानाम् इदानीन्तनकाले विराजमानानामपि वैदिकं ज्ञानं वेदे किमस्ति इति वयमपि ज्ञातुं न शक्नुयाम यदि तस्य अनुवादः न क्रियते। कालिदासस्य काव्यस्य रसास्वादं संस्कृतज्ञाः कर्तुं न शक्नुयुः। प्रथमवाक्ये मया संस्कृतज्ञः असंस्कृतज्ञः इति न योजितं, यतः इदानीं यथा स्थितिरस्ति तत्र संस्कृतज्ञाः अपि अनुवादं विना वेदस्य अर्थं ज्ञातुं न शक्नुवन्ति। वैदिकी भाषा काचिदन्या एव अस्ति। भाष्यकाराः किं कृतं, भाष्यं रचितवन्तः इत्युक्ते तस्य अनुवादमेव कृतवन्तः खलु, वैदिकभाषातः संस्कृतभाषया अथवा एकविध संस्कृतभाषातः अपरविध संस्कृतभाषया। वैदिकभाषा संस्कृतभाषा इति व्यवहारः अस्माभिः तथा न क्रियते। वैदिक लौकिक इति व्यवहारस्तु वर्तते। पाणिनीय तन्त्रे पाणिनिः भगवान् स्वयमेव वेदः लोकः इति पृथक् पृथक् प्रयुङ्क्ते, तेन वैदिकभाषा लौकिकभाषा इति वयं वदामः। भाष्यकाराः वैदिकभाषायाः लौकिकभाषायाम् अनुवादं कृतवन्तः, अत एव वयं संस्कृतज्ञाः अपि वेदे विद्यमानं तत्त्वं ज्ञातुं शक्नुमः। कालिदासादीनां काव्यं तु इदानीं वयं संस्कृतं पठामश्चेत् स्वयं पठित्वा ज्ञातुं शक्नुमः, किन्तु असंस्कृतज्ञाः कथं जानीमः। इदानीं वैज्ञानिक क्षेत्रे अथवा आधुनिक विविध ज्ञान क्षेत्रे अपि न्यूटन महोदयस्य कैल्कुलस इति वर्तते, लॉज ऑफ मोशन इति वर्तते, गतिसूत्राणि, थियरी ऑफ रिलेटिविटी अस्ति, थियरी ऑफ एवोल्यूशन अस्ति, इंटरप्रिटेशन ऑफ ड्रीम्स सिग्मंड फ्रायड महोदयस्य। एते ग्रन्थाः विश्वजनीनाः ग्रन्थाः सन्ति। सर्वत्र सर्वदेशेषु तत्तद् शास्त्राणि ये पठन्ति, नाम गणितशास्त्रं वा भौतशास्त्रं वा मनस्तत्त्वं वा ये पठन्ति, तैः एते ग्रन्थाः पठनीयाः भवन्ति। यदि अनुवादः न स्यात् तर्हि एतेषाम् इदं ज्ञानमपि विश्वजनीनं न स्यात्। अतः अनुवादस्य महती भूमिका वर्तते ज्ञानस्य प्रसरे। संस्कृतेः विकासे अनुवादस्य महती भूमिका वर्तते। तत्र किञ्चित् मया लिखितमस्ति, तावत् सर्वं न वदामः। इदानीम् एकम् उदाहरणं वदामश्चेत्, इदानीं संस्कृतनाटकं पठामश्चेत् वयं जवनिका इति शब्दं प्राप्नुमः। संस्कृतनाटकानि अपि अनन्तरकाले भारतीयभाषायां लिखितानि। अयं जवनिका इति यः शब्दः स तु ग्रीक् शब्दादेव आगतः अस्ति। ग्रीक् नाट्यशास्त्रस्य प्रभावादेव जवनिकापातस्य प्रसङ्गः आगतः इति वदन्ति। नालन्दा विश्वविद्यालये ग्रीक् तर्कशास्त्रेण सह बौद्धतर्कशास्त्रस्य सम्मेलनम् आसीत्। तेन बौद्धतर्कशास्त्रस्य महान् विकासः जातः इत्युच्यते। बौद्धमतस्य चीन जापान आदि देशेषु समग्र एशिया भूभागस्य दक्षिण पूर्व भागे
सौत् ईस्टर्न् एशिया मध्ये बौद्धमतस्य प्रसारः यः आसीत्, अनुवादः एव तस्य मूलम्। भारतवर्षे क्रैस्तमतस्य प्रसारं पश्यन्तु, तत्रापि बैबल् ग्रन्थस्य अनुवादः महतीं भूमिकां वहति। अनुवादस्य प्राचीनत्वविषये पश्यामश्चेत् एतावत्पर्यन्तं यत् अत्यन्तं हार्ड् प्रूफ् इति उच्यते प्राप्तमिति, सुमेर देशे इदानीं तत् इराक् इत्यादि वदन्ति, इराक् इरान् तादृशस्थले आसिरीय सुमेरीय सभ्यता आसीत्, सुमेरियन् सिविलैजेशन्। तत्र कानिचन मृत्फलकानि प्राप्तानि, क्ले टैब्लेट्स। तत्र एकस्मिन् मृत्फलके एव भाषाद्वयेन लिखितं वस्तु, एक एव विषयः भाषाद्वयेन लिखितः। सुमेरियन् लैंग्वेज एकस्मिन् पार्श्वे अस्ति, अक्काडियन् लैंग्वेज अपरस्मिन् पार्श्वे अस्ति, तादृशं प्राप्तम्। अनन्तरम् अत्र एकं चित्रं मया स्थापितमस्ति। इदं चित्रम् अत्यन्तं प्रसिद्धस्य एकस्य प्रस्तरखण्डस्य अस्ति। दिस् स्टोन् इस् कॉल्ड रोसेटा स्टोन्। इदं सम्प्रति तु इंग्लैंड देशे वर्तते। इंग्लैंड देशे तैः तत् स्थापितमस्ति, तेषां म्यूजियम मध्ये, संग्रहशालायां। वस्तुतः इदं मिस्र देशे प्राप्तमासीत्, इजिप्ट देशे। अत्र पश्यन्तु, उपरि अधः अधः इति स्तरत्रये एकत्र हायरोग्लिफिक् मिस्र भाषायाम्, एकत्र ग्रीक भाषायाम्, एकत्र डेमोटिक् भाषायां सर्वत्र समानः विषयः, तिसृषु भाषासु समानः विषयः एकस्मिन् प्रस्तरफलके उट्टङ्कितं वर्तते। अतः तस्य अनुवादस्य प्राचीनत्वं वयम् अस्मादेव कल्पयितुं शक्नुमः। एवम् अत्र मया किञ्चित् लिस्ट्, काचन तालिका अपि संगृहीता वर्तते। एतत् सर्वमपि यूरोप अथवा पाश्चात्य अनुवाद विषये एव अस्ति। प्राच्यानुवाद विषये वयम् इतः परं प्रविशामः, यतः विषयस्तु संस्कृतानुवादः अस्ति। पाश्चात्यानुवाद विषयान् उक्त्वा अनन्तरं प्राच्यानुवादम् उक्त्वा ततः परं संस्कृतानुवादं प्रविशामः। हेलेन् इति कश्चित् राजा आसीत्, आफ्टर् अलेक्साण्डर्, सिकन्दर् इति उच्यते। अलेक्साण्डर् तस्मात् परं हेलेन् इति कश्चित् राजा अभवत्। तस्य काले ग्रीक भाषया सह विविध भाषातः ग्रन्थानाम् अनुवादं कारितवान्। सिसरो, होरेस् इत्यादयः प्रसिद्धाः विद्वांसः पाश्चात्यदेशे रोमन् भाषया ग्रीक दार्शनिकानां ग्रन्थानाम् अनुवादं कृतवान्। बाइबल ग्रन्थः यः अस्ति तस्य भागद्वयम् इति वयं जानीमः, ओल्ड टेस्टमेंट एंड न्यू टेस्टमेंट। ओल्ड टेस्टमेंट हिब्रू भाषायां लिखितम् आसीत्, तस्य अनुवादस्तु क्रैस्तीय द्वितीय तृतीय शतकयोः ग्रीक भाषया कृतः। तस्मादेव अस्य अनुवादेन एव क्रैस्तमतस्य प्रारम्भिकदिनेषु प्रसारः अत्यन्तम् अभवत्। आधुनिक काले अनुवादस्य विषये पश्यामश्चेत् ग्रीक, लातिन इत्यादि भाषायां रचितानां ग्रन्थानाम् अनुवादः, जर्मन भाषया बाइबल ग्रन्थस्य अनुवादः, संयुक्त राष्ट्र संघस्य सभासु इंटरप्रिटेशन्स् इति भवति, कूटनैतिक गोष्ठीषु अनुवादः, चलचित्रादीनाम् अनुवादः। सो अद्यत्वे वस्तुतः अनुवादं यदि कश्चित् सम्यक् अनुवाद कौशलम् अर्जयति तर्हि तस्य कृते विविध कार्याणि तु वर्तन्ते। ट्रांसलेशन इज अ स्किल, सॉफ्ट पावर इति इदानीन्तनकाले उच्यते। किन्तु तदर्थं कौशलं कीदृशम् अपेक्षितम् इत्युक्ते अनेकाः भाषाः ज्ञातव्याः, अनुवादस्य कौशलं ज्ञातव्यम्।
भारतीयानां तु अनुवादक्षेत्रे स्थानम् अधिकमस्ति, नाम अवकाशः अधिकः अस्ति। किमर्थम् इत्युक्ते सुप्राचीनकालादारभ्य यदि वयम् इतिहासं पश्यामः तर्हि भारतीयाः स्वाभाविकतया सहजतया इंडियंस आर बाय नेचर पॉलीग्लॉट्स। पॉलीग्लॉट इत्यस्य कः अर्थः? यः बहुभिः भाषाः व्यवहरति, जानाति इति न, व्यवहारे अस्ति। इदानीं भाषाः जानन्ति तादृशाः बहवः सन्ति। एकः कश्चित् विद्वान् आसीत्, हरिनाथः इति तस्य नाम, हरिनाथ दे। सः 34 लैंग्वेजेस जानाति स्म। अपरः कश्चन अमूल्यचरण विद्याभूषणः इति कश्चित् आसीत्, सः 26 लैंग्वेजेस जानाति स्म। तादृशाः बहवः सन्ति। तैः प्रयत्नेन भाषाः अधीताः, किन्तु तन्न उच्यते। सामान्याः जनाः ये प्रयत्नेन भाषाः न अधीयते तादृशाः अपि भारतीयाः सामान्येन पॉलीग्लॉट्स भवन्ति, बहुभाषा व्यवहारज्ञाः भवन्ति। उदाहरणार्थं वदामश्चेत् इदानीं केरलदेशवास्तव्याः बहवः जनाः कन्नडं तमिळ् भाषां च जानन्ति, मलयाळं जानन्ति एव। एवमेव कन्नडदेशे कर्णाटकदेशे कर्णाटकदेशवास्तव्याः केचन उत्तरकर्णाटके ये वसन्ति ते मराठी भाषामपि जानन्ति, तेलुगु भाषामपि जानन्ति, कर्णाटक भाषामपि जानन्ति। तेलुगु भाषाभाषिणः केचन सन्ति, ते तमिळ् भाषामपि जानन्ति, कन्नड भाषामपि जानन्ति, तेलुगु भाषामपि जानन्ति। पुनः नॉर्थ आंध्र प्रदेश मध्ये ये निवसन्ति ते ओडिया भाषामपि जानन्ति, मराठी भाषामपि जानन्ति, तेलुगु भाषामपि जानन्ति। एवं रूपेण प्रायः अद्यत्वे भारते सर्वे अपि किञ्चिदिव हिंदी भाषां जानन्ति, किञ्चिदिव संस्कृत भाषां जानन्ति। प्रयत्नेन शिक्षयन्ति इति न, स्वतः निसर्गतः व्यवहारतः एवं भाषा विषयकं यत् ज्ञानं सम्पादितं भवति। अतः by nature we Indians, most of the Indians are polyglots. तत्र तत्तत् भाषायाः किञ्चित् इतोपि अध्ययनं कृत्वा अनुवाद कौशलं यदि शिक्षितमस्ति तर्हि वयं अनुवाद क्षेत्रे समीचीन रूपेण बहुविध कार्यस्य अवकाशः वर्तते, तत्र वयं प्रवेष्टुं शक्नुयामः। अन्ते अद्यतन मम प्रसंग नाम प्रस्तुतेः अन्ते एतदेकं विषयम् इममेकं विषयं कथयामि। By nature we Indians are polyglots इति एकं मया उक्तम्। By nature Europeans are not polyglots. इदानीं इंग्लैंड देशं गच्छामश्चेत् तस्य पार्श्वे एव जर्मनी अस्ति, तस्य पार्श्वे एव इटली अस्ति, फ्रांस अस्ति। किन्तु इंग्लैंड देश वास्तव्याः जनाः फ्रेंच भाषां वा जर्मन भाषां वा न जानन्ति, जर्मन देश वास्तव्याः फ्रेंच न जानन्ति, इंग्लिश न जानन्ति। किन्तु अद्य मया अनुवाद विषये यः इतिहासः उपस्थापितः तस्मिन् इतिहासे पाश्चात्य देशस्यैव इतिहासः, अनुवादशास्त्रस्य इतिहासः उपस्थापितः। एतत् किमर्थम् इत्युक्ते यदा मया एतद्विषये अध्ययनम् आरब्धं तदा दृष्टं ट्रान्स्लेशन् स्टडीस् विषये ये ग्रन्थाः सन्ति सर्वत्रापि ग्रन्थेषु ट्रांसलेशन स्टडीज, हिस्ट्री ऑफ ट्रांसलेशन एंड ट्रांसलेशन स्टडीज मध्ये इदमेव प्रथमम् आगच्छति। अनन्तरं ते किं कथयन्ति, इतोपि प्राचीनाः अनुवादाः सन्ति भारतदेशे, चीनदेशे इति वदन्ति। अतः किं जातम्,
अनुवादे अस्माकं यद्यपि प्राचीनत्वमस्ति कौशलमस्ति किन्तु ट्रान्स्लेशन् स्टडीस् इति यः विषयः इदानीमपि भारतदेशे वा देशान्तरे वा पाठ्यमानमस्ति तत्र तु पाश्चात्यकेन्द्रिकता एव वर्तते, प्राच्यकेन्द्रिकता नास्ति। अतः एतद् भाषणस्य विषयसङ्ग्रहकाले मया इदम् अवगतम्। इदानीम् अस्माकं विश्वविद्यालयेषु अपि यत्र यत्र ट्रान्स्लेशन् स्टडीस् इति अस्ति तत्रापि पाश्चात्यकेन्द्रिकता विषये अस्माभिः इतोपि कार्यं करणीयमस्ति इति भाति। अतः अयं तु अपरः विषयः, वयम् अनन्तरं चिन्तयामः। अहम् अत्रैव समापयामि। यदि किमपि प्रष्टव्यं वा ज्ञातव्यमस्ति चेदपि प्रष्टुं शक्यते। नमो नमः महोदय, मम एकः प्रश्नः अस्ति। वदन्तु वदन्तु। महोदय, अहं निशिकान्त पाण्डे, मम गृहं बङ्गप्रदेशस्य माल्दा जनपदे अस्ति। मम अस्मिन् वर्षे एव कुमारभास्करं PhD उपाधिः प्राप्तवान्। तो मम प्रश्नः अस्ति, अनुवाद कौशलं यद् अद्य अस्ति अनुवाद कार्यं, तो एतद् अनुवादकार्ये बहुत्र एतादृशम् अनुवादकार्यं मने ददन्ति। किमपि पुस्तकस्य श्लोकं दृष्ट्वा एव अनुवादं करणीयं। बङ्गभाषा भवतु वा उडिया भाषा भवतु वा मैथिली भवतु वा संस्कृतं संस्कृतं तु भवति एव, किन्तु यदा एतादृशं कार्यं कुर्मः तर्हि कस्मिन् पुस्तकानुसारेण कुर्मः। मन्ये यदा स्टडीस् एव उक्तवान्, विदेशी जनाः स्टडीस् इति पठति, तदा अस्माकं जानकीशरन् इत्यस्य अनुवाद लैंग्वेज स्टडीस् आसीत्। तो एतादृशं कथं संस्कृतस्य इतोपि बहु प्रयोगः कर्तुं शक्नुमः वयं, तद्विषये यदि कृपया वदति। इदानीं भारतीयभाषासु ट्रान्स्लेशन् स्टडीस् विषये उत्तमः ग्रन्थः मया तु न दृष्टः अस्ति एतावता इति एकः विषयः। द्वितीयविषयः अस्ति अनुवादः भिन्नः, अनुवादाध्ययनं भिन्नम्। अतः इदानीं कस्यचन ग्रन्थस्य मया भाषान्तरेण अनुवादः करणीयः। संस्कृतग्रन्थः अस्ति, तस्य वङ्गभाषया वा आङ्ग्लभाषया वा अनुवादः करणीयः। तत्र अनुवादः कथं करणीयः इत्युक्ते तदर्थम् अनुवादाय अपेक्षितानि कौशलानि पुनश्च सम्पत् मया संग्रहणीयम् अस्ति। ऐ शुड् हेव् सम् रिसोर्स्। इदानीम् अहं संस्कृतभाषां जानामि, अहम् आङ्ग्लभाषां जानामि इति कृत्वा एकं गृहीत्वा कमपि अंशं गृहीत्वा अनुवादाय उपविशामि चेत् कदाचित् मम अनुवादकार्यं सुष्ठु पुनश्च अनुवादकार्यं पूर्णं न स्यात्। तदर्थम् ऐ शुड् हेव् सम् रिसोर्स्। तद् रिसोर्स् किमस्ति इति चेत् लेक्सिकान्स् इत्युक्ते डिक्षनरी इति वदन्ति, शब्दकोशः अपेक्षते। कीदृशः शब्दकोशः अपेक्षते? अनुवादकाले अयं मम अनुभवः मया उच्यते, अन्यथापि भवितुम् अर्हति। अनुवादकस्य सकाशे न्यूनातिन्यूनं कोशत्रयं स्यात्। इदानीं संस्कृतभाषातः आङ्ग्लभाषया अनुवादः क्रियते चेत् I should have a Sanskrit to Sanskrit dictionary, अमरकोशादिकं भवितुम् अर्हति। I should have a Sanskrit to English dictionary and I should have a English to English dictionary. एतत् तृतीयमपि भवेत्। So this is a resource. एतद् आधारेण अनुवादः करणीयः भवति। एतत् कदा अपेक्षितं भवति इत्युक्ते अहम् उदाहरणं वदामि। कदाचित् मया एकं कार्यं कृतम् आसीत्। वङ्गभाषया एकं काव्यमस्ति,
चैतन्यचरितामृतमिति काव्यम्। काचन संस्था तस्याः तस्य काव्यस्य संस्कृतानुवादं कारयितुम् इष्टवन्तः, किन्तु तेषां नाम लक्ष्यमिदमासीत् वङ्गभाषया काव्यानि सन्ति, संस्कृतभाषया अपि श्लोकाकारेण तस्य अनुवादः अपेक्षितः अस्ति। इदानीं श्लोकाकारेण यदा अनुवादं कुर्मः तदा श्लोकस्य छन्दो निर्माणाय यः शब्दः झटिति मम मनसि स्फुरति तेन शब्देन छन्दोभङ्गः भवति। तदर्थं मया तस्य उपयुक्तः पर्याय शब्दः अन्वेषणीयः भवति। कुत्र अन्वेषणीयं? तदर्थं तावत् कोशान्तरम् अपेक्षितं भवति। एवं मूलभाषा अस्ति वङ्गभाषा, अत्यन्तं प्राचीन वङ्गभाषा अस्ति। बहूनां शब्दानाम् अर्थः अपि स्पष्टतया कदाचित् न ज्ञायते। तत् ज्ञातुं पुनः मया वङ्गभाषायाः अपि तत्र किं कोशः द्रष्टव्यः भवति। अतः एतादृश रिसोर्स् गृहीत्वा एव यदा अनुवादः क्रियते तदा एव अनुवादः सिद्धः भवति। अन्यथा अनुवादस्तु भवति किन्तु तत्र देयर मे बी सम लूप होल्स, तत्र समस्याः भवेयुः अनुवादे, विश्वसनीयतायां प्रश्नः स्यात्। अतः यद् भवता उच्यते मन्ये यथा मया अवगतं तस्य उत्तरम् एवं रूपेण उक्तम्। महोदय तर्हि संस्कृत डिक्शनरी अमर सिंह का अच्छा होगा या कौन सा अच्छा होगा? संस्कृत डिक्शनरी शब्दकोश। शब्दकोशाः बहवः सन्ति, प्राचीनशब्दकोशाः सन्ति, अमरकोशादयः, आधुनिकशब्दकोशाः अपि सन्ति। तत्र शब्दकोशत्रयम् अत्यन्तं सुन्दरं दृष्टमस्ति। एकं तु विल्सन् महोदयस्य शब्दकोशः वर्तते, H विल्सन्। पुनश्च मोनियर् विलियम्स् महोदयस्य शब्दकोशः वर्तते। पुनश्च आप्टे महोदयस्य शब्दकोशः वर्तते। एतद् विहाय अपि अन्ये शब्दकोशाः स्युः, ते अपि द्रष्टव्याः अवश्यम्। एतत् त्रितयम् अत्यन्तं सुन्दरं दृष्टं मया। प्राचीनशब्दकोशास्तु सर्वेपि अत्यन्तं योग्याः, अत्यन्तं श्रद्धेयाः अस्माकं। विशेषतः अमरकोशः अवश्यमेव द्रष्टव्यः। पुनश्च वाचस्पत्यं शब्दकल्पद्रुमः, एतत् ग्रन्थद्वयमपि बहुधा उपकारकं भवति कदाचित्। महोदय, अस्माकं पठनकाले सर्वं भाषान्तररूपेण संस्कृतं पठितं। भाषान्तरं विना अस्माकं संस्कृतज्ञानम् अपि न भवति। अतः पाठनेपि भाषान्तरस्य अतीव मुख्य स्थानमस्ति इति चिन्तयामि। अस्मिन् विषये तु मतभेदः अस्ति। केचन वदन्ति संस्कृतं संस्कृतेनैव पाठनीयं पठनीयं च, केचन कथयन्ति भाषान्तरेण पाठनीयं पठनीयं च। अयं विषयः दिस् इज ए कंप्लीट डिफरेंट डिबेट ऑन पेडागॉगी। अस्मिन् विषये तु अन्यत्र अन्यदा कदाचित् चिन्तनम् अथवा विशेषज्ञानं मतं स्वीकर्तुं शक्यते।
भाषान्तरेण न पाठनीयम् इत्यपि मया न उच्यते, भाषान्तरेण एव पाठनीयम् इत्यपि न उच्यते। वस्तुतः एतद्विषये अहमेकं स्मरामि, कश्चित् अत्यन्तं प्रसिद्धः अध्यापकः, तस्य तस्य अध्यापकस्य सकाशे अपरः PhD कृतवान्, PhD करणात् परं विश्वविद्यालये पाठयन् आसीत्। कदाचित् पाठनकाले कदाचित् ज्येष्ठः यः अध्यापकः अस्ति सः इमं पृष्टवान्, किं भो भवता पाठनं कथं प्रचलति, अत्यन्तं बोरिङ्ग् कार्यमस्ति महोदयः, जामिताम् अनुभवामि। किमर्थं भोः तथा उच्यते, अध्यापनं तथा बोरिङ्ग् इति उच्यते, समान एव विषयः प्रतिवर्षं पाठ्यमानं भवति, तत्र किमस्ति, बोरिङ्ग् भवत्येव इति तेन उक्तं। तदा यः ज्येष्ठः आसीत् सः उक्तवान्, ओ भवान् तर्हि विषयं पाठयति, छात्रं न पाठयति इति उक्तवान्। अतः भाषान्तरेण पाठनीयं वा न वा इति विषयः तदा तत्र आगच्छति, कं पाठयामः। अहं चिन्तयामि तत्रैव एतस्य उत्तरमस्ति, संस्कृतेनापि पाठयितुं शक्यते, भाषान्तरेणापि शक्यते। अतः अयं तु भवतां मतं पूर्णतया असत्यमित्यपि न वदामः, किन्तु तद्विषये इतोपि गम्भीरं चिन्तनम् अपेक्षितं, तावदेव। तर्हि अद्य तत्र समापयामः महोदय। एवमेवम्, इतोपि दिनद्वयमस्ति एव। एवमेव। तर्हि अद्य अस्माकं अनुवाददर्पणः इत्यस्य सत्रस्य प्रथमं दिनं, प्रथमः कालांशः अत्र सम्पद्यते। डॉक्टर राकेशदास महोदयाय वयं सर्वे कार्तज्ञं व्याहरामः। एवं च अत्र उपस्थितेभ्यः सर्वेभ्यः धन्यवादान् करोमि। श्वः अपि 7:00 वयं सर्वे अत्र उपस्थिताः भवेम। महान् आनन्दः महोदय। एवं धन्यवादः। शान्तिमन्त्रेण वयं समापयामः। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। ओम शांति शांति शांति। ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवादः। शुभरात्रि। नमस्ते। Record